नमो नमः। श्रीगुरुभ्यो नमः। श्रीशङ्कराचार्यनवावतारं विश्वेश्वरं विश्वगुरुं प्रणम्य वेदान्तशास्त्रश्रवणालसानां बोधाय कुर्वे कमपि प्रयत्नम्। यः विशिष्य प्रश्नः इति न लब्धाः। एकेन किञ्चित् इदं पृष्टं प्रथमवाक्यस्य समन्वयः कथमिति तद् अहं सर्वेषाम् उपकाराय उपयोगाय अत्रापि किञ्चित् निवेदयामि। ह्यः यस्मिन् भागे पाठः आरब्धः तत्र यद्यपि इति आरभ्यमाणस्य वाक्यस्य अन्वयं कृत्वा ततः अग्रे गम्यते। यद्यपि वादिना प्रत्येकं भूम्यादिः आत्मत्वेन नाभ्युपेयते सङ्घातस्यैव तदभ्युपगमात्। सङ्घातः भूम्यादीनां तत्त्वानां चतुर्णां तत्त्वानां सङ्घातात्मकः सङ्घातः एव आत्मा इति तैरङ्गीक्रियते इत्युक्तं। वादिना इत्युक्ते देहात्मवादिना चार्वाकेण। तथापि तथापि तन्मते भवतु तथापि तन्मते प्रत्येकभूतनिराकरणेन भौतिकदेहात्मवादो निराकृतः। इदानीम् अत्र तन्मते भौतिकं भौतिकं भौतिकः यः सङ्घातः तस्य देहत्वं तस्य आत्मत्वम् इति यद् तेन निरूप्यते भौतिकदेहात्मवादः भौतिकः देहः एव आत्मा इति यो वादः स च भौतिकदेहः कीदृशः सङ्घातात्मकः सः वादः निराकृतो भवति। किन्तु भूतनिराकरणेन सङ्घातात्मकदेहात्मवादः कथं निराकृतो भवति इत्यत्र अन्यत् सर्वं हेतुत्वेन निरूपितमस्ति। तस्मिन् मते अवयव्यनङ्गीकारात् तन्मते सङ्घातः कुतः अङ्गीक्रियते इत्यादौ उच्यते अवयवि अनङ्गीकारात् सङ्घातो वक्तव्यः। पुनश्च तत्र पञ्चमतत्त्व अभ्युपगमप्रसङ्गोऽप्यस्ति। पञ्चम तैस्तु चत्वार्येव तत्त्वानि अङ्गीकृतानि इत्युक्तं। यदि यदि अवयवी अपि अङ्गीक्रियते तर्हि अवयविरूपः अवयविरूपं तत्त्वान्तरम् अपि पञ्चमत्वेन अङ्गीकर्तव्यम् आपतति। अतः संयोगादिसम्बन्धाः अपि अभ्युपगम्यन्ते। अतः अत्र इदानीं सम्बन्धाः अपि न सन्ति। तादृशसंयोगसम्बन्धद्वारा अवयवी इति कश्चन जायते इत्यपि नास्ति। अतः इदानीं सङ्घातः एव अत्र भवति न तु अवयवी इति तेन सिद्धम्। किन्तु सङ्घातात्मकः यः सः अत्र देहः स एव आत्मा इति तु तैरङ्गीक्रियते। अत्र अस्माभिर्वक्तव्यं सम्हन्तुरभावात् सङ्घातोऽपि न सम्भवति। वस्तुतः अवयवी तेन अङ्गीकर्तव्यः आपतति इति वक्तव्यं। सः अन्यः विषयः। अत्र तु सम्हन्तुरभावात् इति योज्यते। सम्हन्ता इति कश्चन अङ्गीक्रियते चेत् कः सः सम्हन्ता? स तु चेतनः स्यात्। कर्तृत्वाद्याश्रयः कश्चन चेतनः स्यात्। सः चेतनः कः? आत्मभिन्नो वा आत्मा वा? आत्मभिन्नश्चेत् चेतनः कथम् इति प्रश्नः। आत्मा चेत् सङ्घातात् प्रागेव आत्मनः सत्त्वे पुनः सङ्घातस्य अङ्गीकारेण किं प्रयोजनम् इति प्रयोजनाभावः। एवञ्च आदौ अन्तिमभागः चिन्त्यते चेत् योजना सुलभा भवति। भूम्यादिः आत्मत्वेन नाभ्युपेयते वादिना चेदपि सङ्घातस्य आत्मत्वाभ्युपगमात् प्रत्येकभूतनिराकरणेन भौतिकदेहात्मवादः निराकृतो भवति। तत्र सङ्घातः नोपपद्यते इति निरूपणार्थम् अन्ये सर्वे हेतवः निरूपिताः इति अत्र पङ्क्तियोजना क्रियताम्। प्रायः एतद्विहाय अन्ये प्रश्नाः इति न सन्ति। अन्ते उच्यमानः भागः एकवारं पुनर्निरूपणीयः इति एकः अभिप्रायः आसीत्। अतः तदुच्यते।
अपरिच्छिन्नः आत्मा इति उक्तम्। आत्मत्वं नाम यः आत्मा सः परिच्छिन्नो न भवति, अपरिच्छिन्नः एव। परिच्छेदः अस्ति इति स्वीक्रियते चेत् कुत्रचित् सः नास्ति इति वक्तव्यं भवति। यत्र नास्ति सः तस्य तत्र अभावः वक्तव्यः। इदानीं कालेन तस्य परिच्छेदः इति उच्यते चेत् यस्मिन् काले सः अस्ति ततः ततः प्राक् सः नासीत् इति वक्तव्यम्। ध्वंसः स्वीक्रियते चेत् तदुत्तरम् आत्मा नास्ति इति वक्तव्यं भवति। एवम् अभावे उच्यमाने तादृश अभावस्य प्रतियोगी भवति आत्मा। आत्मनः एवम् अभावप्रतियोगित्वं नाभ्युपेयते। अतः आत्मा अपरिच्छिन्नः इत्यस्य अभावप्रतियोगी न भवति इत्यर्थः। अतः अग्रिम एकत्र पङ्क्तौ उक्तं तेन आत्मा न अभावप्रतियोगी इति, अपरिच्छिन्नः इत्यर्थः। तर्हि ये परिच्छिन्नाः भवन्ति ते अभावप्रतियोगिनः। ते के इत्युक्ते देहेन्द्रियादयः। देहस्य उत्पत्तिरस्ति, वयं जानीमः कदा अयं देहः उत्पन्नः इति। जन्मदिनाद्याचरणमपि अस्ति अस्माकं। तर्हि ततः प्राक् सः देहः नासीत्, कदाचित् मरणं च प्राप्नोति, तदुत्तरम् अयं देहो नास्ति इत्यपि स्पष्टं ज्ञायते। तर्हि एतेषां परिच्छेदो वर्तते। अतः एते अभावप्रतियोगिनः। ये परिच्छिन्नाः ते अभावप्रतियोगिनः, आत्मा तु अभाव अप्रतियोगी इति कृत्वा ये परिच्छिन्नाः देहेन्द्रियादयः ते आत्मानो न भवन्ति इति अत्र उक्तम्। अनन्तरं आत्मनः स्वरूपं स्वप्रकाशबोधरूपः आत्मा इति। स्वप्रकाशबोधरूपाख्ये आत्मनि अद्वैते अपि अनादि अनिर्वचनीय अविद्याकल्पिता कल्पिता अनिर्वचनीया एव एते देहादयः इति सिद्धान्तरहस्यम् इत्युक्तम्। अत्र स्वप्रकाशबोधात्मकः अद्वैतः यः आत्मा नाम चैतन्यात्मकः, स्वप्रकाश स्वस्य प्रकाशनार्थं प्रकाशान्तरं नापेक्षते तादृशः स्वप्रकाशः। स च प्रकाशः भौतिकप्रकाशवत् न, अपि तु बोधरूपः। तादृश स्वप्रकाशबोधरूपाख्यः अद्वैतः अथवा अद्वैतात्मकः अद्वितीयः यः आत्मा, तस्मिन् आत्मनि अनादि अनिर्वचनीय अविद्याकल्पिताः देहादयः इत्यत्र अन्वयः। देहेन्द्रियादयः इति पूर्वत्र यत् पदमस्ति तेन अन्वयो भवति। अनादि अनिर्वचनीय अविद्याकल्पिताः, अनिर्वचनीया विद्यया कल्पिताः एतेपि अनिर्वचनीयाः इति सिद्धान्तरहस्यम्। सम्यक्। एतावत् स्पष्टं चेत् अग्रे गन्तुम् इच्छामि। अत्र कोऽपि प्रश्नः अस्ति चेत् इदानीं पृच्छताम्, अन्यथा अग्रे गच्छामि। आचार्य, अनिर्वचनीयत्वं तु केवलम् आत्मनः न तु अविद्यायाः इति क्वचित् श्रूयते, तदुचितं वा? अनिर्वचनीयत्वम् इत्यस्य कोऽर्थः? पदेन निरूपयितुम् अशक्यम् इति वा? इत्युक्ते अगोचरम्, इन्द्रियैः अगोचरात्मकः पदार्थः इति। एवम्। इन्द्रियाद्यगोचरत्वम् अनिर्वचनीयत्वम् इति न अर्थः। यद् सदिति वा असदिति वा वक्तुं न शक्यते। सत्त्वेन वा असत्त्वेन वा वक्तुम् अशक्यम् अनिर्वचनीयम् इत्यर्थः। आत्मा न अनिर्वचनीयः, आत्मा सद्रूपः। अतः आत्मा सदात्मकत्वात् सत्त्वेन योजयितुं शक्यते। किन्तु यद् इदं सत् इति वा इदम् असत् इति वा यस्य विषये निर्वचनं न सम्भवति तद् अनिर्वचनीयम्। अतः अविद्या या अनादिरूपा अनादिभूता या अविद्या, त्रिगुणात्मिका या अविद्या, सा एव अनिर्वचनीया अथवा तज्जन्यम्। अस्तु आचार्य। तज्जन्यानामपि तत्प्रयुक्तानां तज्जन्यानामपि तस्यामेव अविद्यायां तादात्म्यसम्बन्धेन विद्यमानत्वात्
तत् तत्र अविद्यायाः निराकरणेनैव तज्जन्यानां तत्प्रयुक्तानामपि निराकरणं स्वयं सिद्ध्यति। अथवा तर्हि तेषां च अनिर्वचनीयत्वं स्वयं सिद्ध्यति। आत्मभिन्नं सर्वम् अनिर्वचनीयम्। सर्वम् इति न, आत्मभिन्नं सर्वं। न तथा न, आत्मभिन्नम् इत्यत्र शशशृङ्गादिकमपि अस्ति, तत्तु न अनिर्वचनीयम्। अस्तु। आत्मभिन्नम् असद्भिन्नं च यत् तत्सर्वम् अनिर्वचनीयम् अस्तु इति भवतु सद्यः। एवम् अनिर्वचनीया या अविद्या तया कल्पिताः अनिर्वचनीयाः एव इति सिद्धान्तरहस्यम् इति जातम्। एवं निरूपणकाले ननु बोधरूपः आत्मा इति तव अभ्युपगमात् सुषुप्तौ च बोधाभावात् गाढं मूढोऽहमासम्। इदानीं सुप्तोत्थितः स्मरति गाढं मूढोऽहमासम् न किञ्चिदवेदिषम्, न किञ्चिदवेदिषम् इति कथयति। तर्हि यदि आत्मा बोधरूपः तर्हि सुषुप्तिकाले बोधाभावः कथं स्यात्? आत्मा बोधरूपः इति भवता पूर्ववाक्ये उक्तं, बोधात्मकः आत्मा इति। तथा सति आत्मनः बोधरूपत्वे सुषुप्तिकाले बोधाभावः कथं निरूप्यते इति प्रश्नः भवति वा? बोधरूपः आत्मा इति तव अभ्युपगमात् सुषुप्तौ च बोधाभावात् गाढं मूढोऽहमासं न किञ्चिदवेदिषम् इति सुप्तोत्थितस्य परामर्शात् कथम् अव्यभिचारिता। इदानीम् अव्यभिचारित्वं हेतुत्वेन उच्यते। अनैकान्तिकत्वात् सुषुप्त्ये तत्र अग्रिमपदमस्ति सुषुप्त्येकसिद्धः इति, तद् आनेतव्यं, पश्यामः। अनैकान्तिकत्वं हेतुत्वेन उक्तम्। अनैकान्तिकत्वं नाम अत्र अव्यभिचरितत्वं। किन्तु सुषुप्तिकाले बोधः नास्ति, आत्मा च बोधरूपः। तर्हि बोधाभावकालः इत्युक्ते आत्मा भावकालः। तर्हि सुषुप्तौ आत्मनः अभावात् सः व्यभिचरति। कथम् आत्मा अव्यभिचारी इत्युच्यते इति प्रश्नः। अतः कथम् अव्यभिचारिता तस्य नाम आत्मनः, आत्मनः अव्यभिचारिता कथं? सुषुप्तौ बोधाभावात्। बोधरूपस्य बोधाभावः, बोधरूपः यः आत्मा तस्यैव अभावः इत्येव ग्राह्यं भवति। अतः इदं च आत्मा बोधाभावः कथं ज्ञायते इत्युक्ते न किञ्चिदवेदिषम् इत्यनुभवेन। अतः आत्मा अपि व्यभिचरति। आत्मा अपि व्यभिचरति इत्यतः कथम् आत्मनः अनैकान्तिकत्वम् इत्युच्यते इति इदानीं प्रश्नः। अतः उच्यते, तस्य उत्तरत्वेन उच्यते, एतादृश आशङ्कां निवर्तयितुम् आह सुषुप्त्येकसिद्धः इति श्लोकस्थं पदं। सुषुप्त्येकसिद्धः अनैकान्तिकत्वात् सुषुप्त्येकसिद्धः इति अयमर्थः। आत्मनः सुषुप्तिसाक्षित्वात् न तत्र तदभावः। आत्मा बोधरूपः इति यदुक्तं तत् तथैव, किन्तु सुषुप्तिकाले बोधाभावः इति यदुक्तं तन्न, बोधाभावो न भवति। कथम्? आत्मा सुषुप्तिसाक्षिभूतः। सुषुप्तौ सुषुप्तिकाले साक्षिभूतः, सुषुप्तिः जायते इत्यत्र साक्षिभूतः आत्मा। तत् कथं ज्ञायते? सुषुप्ति साक्षिभूतः आत्मा इति कथं ज्ञातव्यम् इति चेत् तत्र उच्यते, यदि सुषुप्तेः साक्षी न स्यात् तर्हि सुषुप्तिकाले मूढः आसम् इति पश्चात् उत्थानकाले स्मरणं कथं स्यात्? स्मरणं सर्वदा अनुभवध्वंसजन्य संस्कारजन्यं भवति। संस्कारं विना स्मरणं न संभवति। संस्कारार्थं तत्प्राक्कालीनः अनुभवः अपेक्षितः। यद्विषयः अनुभवः तज्जन्य संस्कारः तत्समानविषयकं स्मृतिं जनयति।
घटं दृष्ट्वा घट अनुभवः यदा जायते तादृश अनुभवोत्तरकाले घटविषयक अनुभवजन्य संस्कारः अवशिष्यते। स च संस्कारः भावनाख्य संस्कारः घटविषयक अनुभवजन्यत्वात् घटविषयिणीं स्मृतिमेव जनयितुम् अर्हति। तद्वदत्र अहं मूढः आसम् इति यदि स्मर्यते तर्हि अहं मूढः इति अनुभवः अवश्यं निरूपणीयः भवति। स च अनुभवः कथं लब्धः? सः अनुभवः इत्युक्ते अत्र साक्षिरूपः अनुभवः उच्यते। साक्षी कः? साक्षी आत्मा, बोधरूपः आत्मा अत्र सुषुप्ति साक्षिभूतो भवति। एवं आत्मनः सुषुप्ति साक्षित्वात् न तत्र सुषुप्ति काले तदभावः आत्मनः अथवा बोधस्य अभावः। तत्पदेन तदभावः इत्यत्र तत्पदेन बोधः अथवा बोधात्मक आत्मा इति वा गृह्यताम्, बोधरूपः आत्मा इति वा गृह्यताम्। अतः सुषुप्ति काले बोधरूपस्य आत्मनः अभावो नास्ति। अन्यथा मूढोऽहम् आसम् इति परामर्श अनुपपत्तेः। एतादृश अनुभवं विना स्मृतिः कथं जायते इत्येतन् निरूपयितुं न शक्यते। अग्रे मातृमानमिति मेयानां व्यभिचारित्वे अपि यद् व्यभिचरति तत् किम् इति उच्यते। तत्र न किञ्चिदवेदिशम् इत्यत्र अहं मया इत्युक्ते यत्किञ्चित् विषयक प्रमा न जाता, यत्किञ्चित् विषयक प्रमा अपि न जाता इति गृह्यते चेत् तत्र प्रमा न जाता, प्रमाश्रयः प्रमाता भवति, तर्हि प्रमायाः अभावे प्रमाता अपि नास्ति, तर्हि प्रमाता नासीत् खलु इति प्रश्नः अस्त्येव। आत्मा बोधात्मकः आत्मा अस्ति इत्युच्यते, न किञ्चिदवेदिशमित्यनुभवेन प्रमा न जाता सुषुप्तिकाले इति ज्ञायमाने प्रमाश्रयः यः प्रमाता सोऽपि नास्ति इति वक्तव्यं। तथा सति कथं बोधरूपः आत्मा अस्ति, साक्षित्वेन अस्ति इति उच्यते इति प्रश्नः, तस्य समाधानम् अत्र लभ्यते। मातृमानमिति मेयानां, मातृपदेन प्रमाता, मानपदेन ज्ञानकरणं प्रमाकरणं स्वीक्रियते, मिति पदेन प्रमा स्वीक्रियते प्रमितिः, मेयपदेन प्रमाविषयः प्रमेयपदार्थः स्वीक्रियते। एतेषां व्यभिचारित्वे अपि एते व्यभिचरन्ति, एते जाग्रत्काले सन्ति सुषुप्तौ न सन्ति। एवं व्यभिचारः एकस्मिन् ज्ञाने एकं करणम् अपरस्मिन् ज्ञाने अपरं करणं, विषयाः सर्वदा व्यभिचरन्ति इत्येवम् एतेषां सर्वेषां व्यभिचारित्वे अपि तद्भावाभावसाक्षिणः जाग्रत् स्वप्नकालयोः मातृमानमितिमेयानां यः सद्भावः, सुषुप्तौ मातृमानमितिमेयानाम् अभावः, एतयोरुभयोरपि मातृमानमितिमेयानाम् अभावाभाव साक्षी यः वर्तते, अभावो वा भावो वा, मातृमानमितिमेयानां भावाभावयोः यः साक्षी सः कालत्रयेऽपि तस्य तु कालत्रयेऽपि अव्यभिचारः एव, सः न व्यभिचरति। कालत्रये इत्यस्य तदुत्पत्तेः प्राक् तत्स्थितिकाले तन्नाशकाले एवं कालत्रयेऽपि तस्य व्यभिचारात् अव्यभिचारात् सः न व्यभिचरति इति। ननु इदानीं प्रमाश्रयः प्रमाता इदं तु अस्माभिः ज्ञायते, सर्वे जानीमः। इदं स्वीकृत्य अत्र प्रभाकरपक्षतः प्रश्नो भवति। प्राभाकरमते प्रमाश्रयः प्रमाता, अत्र आश्रयपदेन उपादानकारणम् इति ग्राह्यं, तथा च प्रमातृपरिणामः एव प्रमा भवति। अतः अत्र उच्यते प्रमाश्रयः प्रमाता स एव कर्ता भोक्ता, स एव कर्ता, य एव प्रमाता स एव कर्ता, य एव कर्ता स एव भोक्ता।
एवञ्च प्रमाता कर्ता भोक्ता च एक एव प्रमाश्रयः प्रमायाः आश्रयः सः प्रदीपवत् स्वपरसाधारण सर्वभासकः स्वं परं च भासयति प्रमाता यथा दीपः दीपः स्वप्रकाशद्वारा सकलं पदार्थ सर्वान् पदार्थान् घटपटादीन् भासितुमर्हति किन्तु तादृशस्य दीपस्य भासनार्थं प्रदीपान्तरस्य अपेक्षा नास्ति स्वयं स्वमपि भासयति घटपटादीनपि भासयति तद्वत् अयमपि प्रमाता यथा घटपटादिकं तत्र भासितुमर्हति प्रमाद्वारा तद्वत् स्वात्मनः अपि भासनं तेनैव कर्तुं शक्नोति अतः प्रदीपवत् स्वपरसाधारण सर्वभासकः सर्वपदेन स्वभिन्न सर्वभासकः इति न स्वीकर्तव्यम् अतः स्वपरसाधारण पदं प्रयुक्तं स्वमपि भासयति अन्यानपि भासयति इत्येवं स्वपरसाधारण सर्वभासकः इति न घटादिवत् साक्षिसापेक्षः तर्हि अत्र साक्षी घटभाने यथा कश्चन द्रष्टा साक्षीत्वेन रूपेण अपेक्षते तद्वत् आत्मनः भाने प्रमातुः प्रमाश्रयीभूतः यः प्रमाता तस्य भाने अन्यस्य साक्षिणः अपेक्षा नास्ति इदं कुतः उच्यते इत्युक्ते पूर्वत्र किमुक्तं प्रमातु मातृमानमिति मे यानाम् इत्यत्र प्रमाता अपि स्वीकृतः सः प्रमाता अपि व्यभिचरति साक्षी तु न व्यभिचरति इत्युक्तं तर्हि प्रमाता अन्यः तद्भासक साक्षी अन्यः इति गृहीतं भवति अतः प्रभाकरः पृच्छति प्रमाता यथा अन्यान् प्रमेयान् भासयति तद्वत् स्वात्मानमपि भासयति इति कृत्वा तदतिरिक्तः साक्षी नापेक्ष्यते इति अतः वदति घटादिवत् साक्षि सापेक्षो न प्रमाता इति वदति एवम् अङ्गीक्रियमाणे सुषुप्तौ प्रमाता व्यभिचरति इत्यपि अङ्गीकर्तव्यम् आपतति अतः अग्रे पश्यामः एवं प्रमातुः स्वभासकत्वसम्भवात् तदतिरिक्तः साक्षी नापेक्षते इति स्थिते अत्र उच्यते विकारित्वेन स्वविकार साक्षित्व अनुपपत्तेः पूर्वमेव उक्तम् अत्र प्रमातुः परिणामात्मकः तन्निष्ठः तादात्म्येन तन्निष्ठः धर्मः प्रमा भवति इति तथा सति स्वयं विकरोति अतः विकार रूपेण अत्र प्रमा उत्पद्यते अतः अयं विकारी भवति अतः तस्य प्रमातुः प्रमाश्रयभूतस्य प्रमातुः विकारित्वेन स्वविकार साक्षित्व अनुपपत्तेः तथा उच्यमाने स्वविकारः स्व अभिन्नः स्वाभिन्नस्य विकाररूपत्वात् दृश्यत्वं भवति दृश्यत्वे सति द्रष्टृत्वं दृश्यत्वम् एकस्मिन्नेव आपतति इति स्थितिः अतः वदति अग्रे दृश्यस्य द्रष्टृत्वाभावात् यद्दृश्यं तद्द्रष्टृ न भवति यद्द्रष्टृ तद्दृश्यं न भवति द्रष्टृ दृश्ययोः भेदः अत्यन्तम् अपेक्षितः यदि प्रमातायः प्रमाश्रयभूतः तस्य प्रमात्मक विकार आश्रयत्वात् सः विकारी भवति तत्र विकार विकारिणोः नाम कार्यकारणयोः उपादान कार्यकारणयोः कार्य उपादान कारणयोः तादात्म्य संबंधे उच्यमाने अभेदसिद्धः अभेदे सति विकाराः अत्र दृश्यं भवति तदभिन्नः एव अयमपि इति कृत्वा अस्यापि दृश्यकोटौ एव अन्तर्भावात् द्रष्टृत्वं न संभवति इत्युक्तम् विकारित्वेन स्वविकार साक्षित्व अनुपपत्तेः स्वविकारं स्वयमेव प्रकाशयति इत्येतन् न युक्तम् इति स्वविकार साक्षित्व अनुपपत्तेः दृश्यस्य द्रष्टृत्व अभावात् यद्दृश्यं तद्द्रष्टुं न भवति अत्र विकारस्य
तस्य विकारः प्रमा चेत् अयं विकारी कुतो भवति इत्युक्ते तत्र उच्यते उपयन् अपयन् धर्मो विकरोति हि धर्मिणं। तम यः धर्मी सः धर्मेण विकृतः एव भवति इति। भवतु अत्र प्रमातुः परिणामित्वेन दृश्यत्वात्। अयं प्रमाता कथं दृश्यो भवति इत्युक्ते सः परिणामी तस्य परिणामाः एव प्रमाः भवन्ति। तर्हि तस्य जन्यत्वेन दृश्यत्वात् एकस्य कूटस्थस्यैव सर्वसाक्षित्वात्। न सः इदानीं परिणामी भूत्वा अपि साक्षी इति अङ्गीक्रियते चेत् तद्भिन्नपरिणामे जाते अयं परिणामी अपि अन्यो जातः। परिणामभेदेन परिणामिभेदोऽपि भवति। अतः यः प्रमात्मकपरिणामस्य साक्षी, यः कर्तृत्वात्मकपरिणामस्य साक्षी, यः भोक्तृत्वात्मकपरिणामस्य साक्षी, सः सर्वोऽपि परस्परं भिन्नः इति स्यात्। यतः इदानीं विकाराः भिद्यन्ते। एकत्र प्रमा, अपरत्र कर्तृत्वम्, अपरत्र भोक्तृत्वम् इति परिणामाः भिद्यन्ते। तत्तत् परिणामी अपि भिद्यते। यः इदानीं प्रमाता सः प्रमाश्रयः, कर्तृत्वाश्रयस्तु कर्ता भवति न तु प्रमाता, भोक्तृत्वाश्रयस्तु भोक्ता भवति न तु प्रमाता न वा कर्ता इति स्थितौ साक्षी भिद्येत। अतः कश्चन एकः अनुगतः कूटस्थः एतेषु विक्रियमाणेष्वपि यः न विक्रियते तादृशः एव कश्चन अत्र साक्षित्वेन रूपेण वक्तव्यः। अतः उच्यते प्रमातुश्च परिणामित्वेन दृश्यत्वात् एकस्य कूटस्थस्यैव सर्वसाक्षित्वात्। एकः कूटस्थः एव अत्र साक्षी भवितुमर्हति। कूटस्थः विक्रियाविहीनः कश्चन एकः। एकः इत्यनेन अनुगच्छति यः सः अनुगतः कश्चन सः एव। अनुगतः इत्युक्ते अत्र विभिन्नपरिणामेषु जायमानेषु अपि अनुवर्तमानः, एकत्वेन अनुवर्तमानः स एव साक्षी इत्युक्तम्। अत्र इदानीं पुनः प्रश्नः एतावता प्रायः अवगम्यमानमस्ति इति मन्ये। अत्र इदानीं पुनः प्रश्नः भवति, ननु एकः कूटस्थो निर्धर्मकः साक्षी नाद्रियते। एकः कूटस्थः निर्धर्मकः, निर्धर्मकः इत्यपि वक्तव्यं। कुतः? पूर्वम् उक्तं यस्य धर्माः जायन्ते सः धर्मी, धर्मेण अयमपि विक्रियते। तर्हि अयं यः साक्षी इति निरूप्यमाणः सोऽपि धर्मी इति उच्यते चेत् तस्यापि विकृतत्वम् आगतं, विकारित्वम् आगतम्। अतः वक्तव्यं भवति निर्धर्मकः इति वक्तव्यमेव भवति। यः अत्र कूटस्थः निर्धर्मकः विक्रियादिरहितः तादृशः कश्चन साक्षी अस्ति इति नाद्रियते अप्रामाणिकत्वात्। अत्र किं प्रमाणम् इति वक्तव्यम्। साक्षी तादृशः एव भवेत् इत्यत्र किं प्रमाणम्? तादात्म्य सम्बन्धेन अत्र विकाराणाम् आश्रयः स्वयं विकरोति, स एव साक्षी अपि भवतु। कुतः? कश्चन निर्धर्मकः, कश्चन एकः अनुगतः कल्पनीयः, प्रमाणाभावे तु न कल्पनीयः। अतः प्रमाणं नास्ति इत्युच्यते चेत् अत्र अयं विचारः त्यक्तव्यो भवति इति मत्वा अप्रामाणिकत्वात्, प्रमाणेन निरूपयितुमशक्यत्वात् तादृशः कश्चन एकः कूटस्थः साक्षित्वेन न स्वीकर्तव्यः, तथा स्वीकर्तुं न शक्यते इति आक्षेपः। तत्र इदानीं प्रमाणानि प्रदर्शनीयानि। तमेव भान्तम् अनुभाति सर्वं तस्य भासा सर्वमिदं विभाति। तमेव एकः कश्चन वर्तते, सः भाति, तं भान्तम् अनुभाति सर्वम्, अन्यत् सर्वमपि तं भान्तम् अनुभाति। सः एकः कश्चन भाति। भाति इत्यस्य कोऽर्थः? भाति अपरोक्ष विषयो भवति, अपरोक्षज्ञानविषयो भवति इत्यर्थः। अहम् इति यः अपरोक्षव्यवहारः तादृशस्य विषयो भवति कश्चन एकः। सः कश्चन अपरोक्षव्यवहारविषयः यः
तम अनुसृत्य अन्ये सर्वेपि भान्ति अनुभाति सर्वं तमाश्रित्यैव अन्यत् सर्वं भासते आत्माश्रिततया एव सर्वं भासमानम् अस्ति यतः सदिति यः अनुभवः सन् सत् इति यः अनुभवः सः अपरोक्षानुभवः तत्र आत्मा भासते तदाश्रित्यैव अन्यत् सर्वं घटः सन् पटः सन् इत्यादि अनुभवः यो यः अनुभवः स सर्वोऽपि तादृशम् अस्तित्वानुभवं सत्तानुभवम् आश्रित्य एव अनुभूयमानं वर्तते इत्यतः अनुभाति सर्वम् इति उच्यते अत्र तस्य भासा सर्वमिदं विभाति इत्यत्र किञ्चित् ज्ञातव्यं तस्य भासा इति उच्यते तर्हि तत् तत्सम्बन्धि भासः इति वा भाः इति वक्तव्यं वा तथा सति निर्धर्मकत्वं कथं तत्सम्बन्धित्वम् आगतं चेत् सम्बन्धे सति द्वयम् अपेक्षितं सम्बन्धिनौ द्वौ अपेक्षितौ तर्हि सः अन्यः भाः अन्या इति स्यात् अतः उच्यते तस्य भाषा इत्यत्र अभेदेनैव स्वीकारः कर्तव्यः षष्ठी अभेदे स्वीकर्तव्या तथा सति तदभिन्न भाषा सर्वमिदं विभाति इति योजनीयं भवति तस्य भाषा सर्वमिदं विभाति भाति अपरोक्षज्ञानविषयो भवति इत्यर्थः यदि आत्मतादात्म्यापन्नं यः आत्मा अपरोक्षेण भासमानः तादृश आत्मतादात्म्यापन्नं तर्ह्येव सर्वं भाति अन्यथा तु न भाति इत्यर्थः घटपटादिकं घटस्सन् पटस्सन् इत्यादिषु अनुभवेषु सन् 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 इति यः अनुवर्तमानः अनुगतः अनुभवः तत्र आत्मा विषयीभूतः तादृशे आत्मनि अभेदेन भासन्ते घटपटादयः अत्र सामानाधिकरण्यप्रयोगः अपि तत्र दृश्यते घटस्सन् इति अतः तादृश आत्मनि तादात्म्येन भासमानत्वात् घटपटादयः अपि भान्ति अन्यथा तु न भान्ति शशशृङ्गादिवत् शशशृङ्गादीनां तु आत्मतादात्म्यापत्तिर्नास्ति तर्हि आत्मतादापत्यभावात् ते असतः एव न कदापि भान्ति एवं तस्य भाषा सर्वमिदं विभाति इत्युक्तं पुनश्च न दृष्टेः द्रष्टारं पश्येः अदृष्टो द्रष्टा दृष्टिः इति इत्यनेन अत्र वृत्तिज्ञानं स्वीक्रियते वृत्तिज्ञानस्य दृष्टेः वृत्तिज्ञानं नाम इन्द्रियादिजन्यं ज्ञानं प्रमाणजन्यं यद् ज्ञानं तत्र मनः अथवा अन्तःकरणस्य वृत्तयः जायन्ते इति अस्माभिर्निरूप्यते तत्र ग्रन्थान्तरेषु परिभाषादिग्रन्थेषु तत्र विशदतया वृत्त्युत्पत्त्यादिकं निरूपितमस्ति तदत्र साक्षादेव स्वीक्रियते तथैव स्वीकृत्य अग्रे गम्यते इन्द्रियादि प्रमाणजन्य वृत्तयः अत्र दृष्टिपदेन स्वीक्रियन्ते दृष्टेः इत्यत्र तस्य द्रष्टा भासकः दृष्टेः द्रष्टा यः तं न पश्येः इत्यत्रापि एवं तं यथा घटपटादिकं वृत्तिद्वारा विषयीक्रियते तद्वत् सः दृष्टेर्द्रष्टा वृत्तिद्वारा विषयीकर्तुं न शक्यते यथा दृष्टिः नाम वृत्तिः प्रमाणजन्यवृत्तिः घटपटादिकं गृह्णाति तस्य भासकः दृष्टेर्द्रष्टायः सः तं न पश्येः इति कथनेन सः यः दृष्टेर्द्रष्टा वृत्तीनां भासकः सः वृत्तिभिरेव विषयीकर्तुं न शक्यते इति अत्र निरूपितम् अदृष्टो द्रष्टा सः द्रष्टा भासकः किन्तु अदृष्टः वृत्त्या अविषयीकृतः वृत्ति अविषयीकृतः वृत्तिभासकः अदृष्टो द्रष्टा इत्युक्तम् स एव कुतः द्रष्टा तद्भिन्नः कश्चन द्रष्टा स्यात् खलु इति चेत् तथा न नान्योतोऽस्ति द्रष्टा अतः वृत्तिप्रकाशकः यः द्रष्टा दृष्टेर्द्रष्टा ततः अन्यः द्रष्टा कोऽपि नास्ति नान्यः अतः अस्ति द्रष्टा अतः आत्मनः स्वप्रकाशात् आत्मनः अन्यः
द्रष्टा कोऽपि नास्ति, नान्योतोऽस्ति द्रष्टा इत्यादि वदता। एवम् अत्र प्रमाणं नास्ति इति पूर्वपक्षिणा उक्तं, प्रमाणमस्ति इति दर्श्यते। किं प्रमाणं? प्रमाणमात्रं न, प्रमाणराजः वेदान्तः, प्रमाणराजः वेदान्तः, तेन प्रमाणराजेन वेदान्तेन तस्यैव, तस्यैव इत्युक्ते पूर्वं यः उक्तः सुषुप्तौ अपि मातृमानमितिमेयानां यः साक्षी, तेषां भासकः यः साक्षी, तस्यैव तेषां भासकः यः यः प्रमातृभिन्नः, तस्यैव सर्वसाक्षित्वेन अभिषिक्तत्वात्, अभिषिक्तत्वं नाम ज्ञापितत्वात् इत्यर्थः। प्रमाणैः ज्ञापनं क्रियते, अतः तस्यैव प्रमातृ प्रमाण प्रमेय प्रमेयादीनां भासकस्यैव सर्वसाक्षित्वेन अभिषिक्तत्वात्, अभिषिक्तत्वात् अत्र तादृशः कश्चन साक्षी निर्धर्मकः कश्चन निर्धर्मक एव कश्चन साक्षित्वेन ग्राह्यः इत्युक्तं भवति। अत्र कश्चन आक्षेपः, ननु महदेतदिन्द्रिय इन्द्रजालम्, इदं किमपि किमपि उच्यते, इदं केन अवगन्तुं शक्यते? क्लिष्टमस्ति। महत् इन्द्रजालमिदम्, इन्द्रजालम् इत्यस्य कोऽर्थः? तस्य प्रभावः ज्ञायते, किं जातमिति केनापि नावगम्यते, तादृशम् इन्द्रजालम्। अतः अत्र उच्यते इदमपि महद् इन्द्रजालं, किं चलति न ज्ञायमानमस्ति। अतः कुतः एवम् इन्द्रजालम् इत्युच्यते? प्रमाश्रयान् अकूटस्थान् विहाय, प्रमाश्रयभूताः, ये प्रमाश्रयः आत्मा इति प्राभाकरेण यदुक्तं तदत्र प्रमाश्रयान् अकूटस्थान्, ते कूटस्थाः न, ते परिणामिनः। प्रमा अस्मात् जायते, अयं च उपादानकारणम्, अतः अयं परिणामी, अतः कूटस्थो न। एवं प्रमाश्रयान् अकूटस्थान् विहाय कूटस्थम् अप्रमाश्रयमेव, प्रमा अनाश्रयः इत्यर्थः, अप्रमायाः आश्रयः इति न, प्रमाश्रय भिन्नः इत्यर्थः। अप्रमाश्रयमेव प्रमाणराजः सर्वसाक्षिणं करोति इति। प्रमाणराजः वेदान्तः प्रमायाः आश्रयं परित्यज्य प्रमायाः अनाश्रयं कञ्चन सर्वसाक्षी इति निरूपयति खलु। इदं किमिदं चलति? इन्द्रजालम् इति पृच्छति। सत्यं बाढम्, इन्द्रजालमेव एतत्, सत्यं भवतु, इन्द्रजालमेव भवतु, किन्तु स्वप्नवत् अविद्याविलसितत्वात्। कुतः इन्द्रजालमेव भवतु इत्युच्यते? स्वप्नः अस्माभिः चिन्तनीयः। स्वप्ने सर्वांशेन कार्यकारणभावः किं चलति इत्यत्र कार्यकारणभावः अवगन्तुं न शक्यते, किन्तु तद्भवति, अवश्यम् अनुभूयते अस्माभिः, किन्तु उत्थिते सति झटिति तस्य पुनरनुभवो नास्ति। तादृशम् एव इदं जगत्, तादृशमेव इदं, तादृशी एव इयं व्यवस्था। अतः अत्र उच्यते स्वप्नवद् अविद्या विलसितत्वात्। स्वप्नः स्वप्ने अनुभूयमानाः सर्वे पदार्थाः अत्र अविद्याजन्याः इत्यतः ते तत्काले अनुभूयन्ते, किन्तु प्रमाणजन्यज्ञाने सति बाध्यन्ते च। तद्वदेव समग्रः प्रपञ्चः, अतः इदम् इन्द्रजालमेव इति अङ्गीक्रियते। अस्तु, इदम् इन्द्रजालमेव भवतु इति। किन्तु तथापि दृश्यस्य घटादिवज्जडत्वेन, दृश्यस्य घटादिवज्जडत्वेन कथं प्रमाश्रयत्वम्? दृश्यं प्रमाता तर्हि परिणामित्वात् सः दृश्यकोटौ अन्तर्भूतः इत्युक्तम्। अतः दृश्यस्य एव द्रष्टृत्वं न सम्भवति, अतः प्रमाश्रयः साक्षित्वेन अङ्गीकर्तुं न शक्यते इति भवद्भिरुक्तं। किन्तु दृश्यस्य घटादिवत् जडत्वेन, दृश्यं यत् यः दृश्यपदार्थः सः जडो भवति, अतः कथं जडः प्रमायाः आश्रयो भवति? प्रमा नाम चैतन्यधर्मः खलु, ज्ञापनं, कस्यचित् विषयस्य प्रकाशनं प्रमा इत्युच्यते। तर्हि प्रकाशनं जडस्य धर्मः इति कथं वक्तुं शक्यते इति प्रश्नः।
दृश्यस्य घटादिवज्जडत्वेन दृश्यस्य इत्यनेन इदानीं प्रमाश्रयस्य इति प्रमातुः इति स्वीक्रियताम्। अतः कथं प्रमाश्रयत्वम् इति प्रमायाः आश्रयः कथं भवितुमर्हति सः इति चेत् न दर्पणादिवत् स्वच्छत्वेन चित् प्रतिबिम्बग्राहकत्वात् चिदात्माध्यासाद्वा। अस्तु, दर्पणादिवत् स्वच्छत्वेन अत्र तस्य स्वभावः, स्वच्छत्वं तस्य स्वभावः। स्वच्छत्वं नाम किम् इति पुनः प्रश्ने सति चित् प्रतिबिम्बग्रहण सामर्थ्यम् एव स्वच्छत्वं। चित् प्रतिबिम्बग्राहकत्व योग्यत्वं स्वच्छत्वम् इति भवतु प्रकृते। तद्वत् दर्पणादिवत् स्वच्छत्वेन अत्र दर्पणः आलोकस्य प्रतिबिम्बग्राहको भवति। अयं तु अत्र प्रमाश्रयः प्रमाता तु चित्प्रतिबिम्बग्राहको भवति इति एतावद् वैलक्षण्यम्। एवं चित्प्रतिबिम्बग्राहकत्वात् तस्य प्रमाश्रयत्वं भवितुमर्हति इत्युच्यते। किन्तु तत्र चित्प्रतिबिम्बग्राहकत्वं सामर्थ्यमस्ति चेत् तावता अन्यभासकत्वं कथम् आयाति? जडं जडमेव खलु इति पुनः प्रश्ने सत्युच्यते चित्तादात्म्याध्यासाद्वा। अस्तु, स्वच्छत्वात् चित् प्रतिबिम्बग्राहकत्वं चित् प्रतिबिम्बग्राहकत्वात् स्वप्रतिबिम्बित चित्तादात्म्यम् अपि अनुभूयते, अध्यस्यते आरोप्यते। एवञ्च यः अत्र प्रमातृत्वेन उच्यमानः पदार्थः सः स्वच्छः स्वच्छत्वात् चित् प्रतिबिम्बग्रहणं कर्तुम् अर्हति समर्थः। यतः चित् प्रतिबिम्बग्रहणम् अस्मिन् भवति अतः चित् तादात्म्यम् अपि आरोप्यते, अध्यस्यते अस्मिन्। चित्तादात्म्याध्यासात् अस्मिन्नपि चिदभेदः आगतः, आरोपितः अभेदः भवतु किन्तु अभेदः चिदभेदः अंशतः आगतः। तथा सति चिदभेदात् अध्यस्तचिदभेदात् अत्र प्रमा आश्रयत्वं तु युज्यते एव इति अस्य उत्तरं। दर्पणादिवत् स्वच्छत्वं स्वच्छत्वात् चित् प्रतिबिम्बग्राहकत्वं चित्प्रतिबिम्बग्राहकत्वात् प्रमाश्रयत्वं कथम् इति पुनः प्रश्ने क्रियते। चित्प्रतिबिम्बग्राहकत्वात् चित्तादात्म्यप्राप्तिः, चित्तादात्म्य अध्यासः, चित्तादात्म्य अध्यासात् अत्र इदानीं प्रमा आश्रयत्वम् अस्मिन् वक्तुं युज्यते इति सिद्धम्। अत्र इदानीम् अन्यः प्रश्नः समयः अस्ति। आचार्यः प्रष्टुमर्हामि वा अधुना? अवश्यम्। इदानीम् अन्तःकरणेषु आत्मभिन्नपदार्थेषु अन्तःकरणेषु कः प्रमाता? बुद्धिः, चित्तम्, अहङ्कारः, मनः इति चत्वारि अन्तःकरणानि इति उक्तानि। तेषु कः एषः प्रमाता यत्र चित् प्रतिबिम्बत्वग्राहकत्वं वर्तते? निश्चयात्मिका बुद्धिः इत्युच्यते खलु। आम्, तत्र ज्ञानं साधारणतया गृह्यते। ज्ञानं निश्चयात्मकं चेत् तत्र बुद्धिः, संशयात्मकं ज्ञानं चेत् तत्र मनः। अत्र प्रमाता इति पदेन तु निश्चयात्मिका बुद्धिः ग्राह्यः। एवं बुद्धिः। अस्तु आचार्य। अस्तु, अन्यः कोऽपि प्रश्नः अस्ति चेत् उच्यताम्, अथवा अन्यथा अग्रे गच्छामः। अस्तु, अग्रे गच्छामः। ननु निरूपस्य निरवयवस्य कथं प्रतिबिम्बः? भवद्भिरुच्यते चित् प्रतिबिम्बग्रहणसामर्थ्यम् अन्तःकरणे वर्तते इति। भवतु, किन्तु प्रतिबिम्बे बिम्बस्यापि अपेक्षा वर्तते, न केवलम् उपाधेः। दर्पणः अस्ति किन्तु आलोक एव नास्ति चेत् कस्य प्रतिबिम्ब, घटपटादिकमेव नास्ति चेत् कस्य प्रतिबिम्बः दर्पणे स्यात्? अतः बिम्बापेक्षा वर्तते। किन्तु अत्र यद् बिम्बत्वेन भवद्भिरुच्यते, एकः कूटस्थः इति कश्चन उच्यते, सः निरवयवः इत्यपि उच्यते।
सावयवत्वे परिणामित्वं तर्हि व्यभिचारित्वं स्यात्, अतः निरवयवः इत्यपि वक्तव्यं, निर्धर्मकः इति। तर्हि नीरूपस्य निरवयवस्य कथं प्रतिबिम्बः, कथम् अस्य प्रतिबिम्बः भवितुमर्हति इति प्रश्नः। तत्र उच्यते का अत्र अनुपपत्तिः, कुतः न स्यात्? नीरूपत्वे सति निरवयवत्वे सति प्रतिबिम्बो न भवति इति कुतः उच्यते? यतः विभ्रमहेतूनां विचित्रत्वात्। अत्र विभ्रमहेतवः बिम्बभूताः बहवः बहुधा सन्ति। एकमुच्यते जपाकुसुमरूपस्य नीरूपस्यापि। नैयायिकरीत्या वयं चिन्तयामः चेत् तत्र गुणः गुणः सर्वदा द्रव्ये एव स्थातुमर्हति। गुणे गुणः नाङ्गीक्रियते, गुणे गुणानङ्गीकारः अत्यन्तं प्रसिद्धः। तर्हि जपाकुसुमरूपं दर्पणे प्रतिबिम्बते वा न वा? रूपं प्रतिबिम्बते। रूपे रूपमस्ति वा, रूपान्तरमस्ति वा? नास्ति। तर्हि रूपं नीरूपं भवति। रूपे रूपस्य रूपान्तरस्य अभावात् रूपं स्वयं नीरूपं भवति। पुनः अवयवाः अपि द्रव्यस्यैव भवन्ति, न तु गुणस्य। तर्हि जपाकुसुमरूपस्य रक्तवर्णस्य रूपमपि नास्ति, अवयवाः अपि न सन्ति। तर्हि नीरूपं निरवयवं यद् रूपं तत् स्फटिकादौ दर्पणादौ वा अवश्यं प्रतिबिम्बते। तर्हि नीरूपस्य निरवयवस्य कथं प्रतिबिम्बः इति प्रश्नस्य कः अर्थः? कुतः एवं, का अत्र अनुपपत्तिः का इति प्रश्नः। विभ्रमहेतूनां विचित्रत्वात्। जपाकुसुमरूपस्य नीरूपस्यापि स्फटिकादौ प्रतिबिम्बदर्शनात्। स्फटिकादिषु स्वच्छपदार्थेषु दर्पणादयः सन्ति, तेषु मणयः अपि स्युः केचन। एवं तेषु प्रतिबिम्बदर्शनात्। पुनश्च शब्दस्यापि प्रतिशब्दाख्यप्रतिबिम्बोपलम्भात्। शब्दः अपि गुणः, तस्मिन्नपि रूपं नास्ति। अस्तु, कथञ्चित् रूपे तु रूपं नास्ति, किन्तु स्वयं रूपमेव खलु, स्वयं रूपं। तर्हि तत्र अन्यरूपान्तर अपेक्षा नास्ति चेदपि स्वयं रूपमस्ति, अतः प्रतिबिम्बते इति उच्यताम्। निरवयवत्वम् अपि तत्र अस्तु, स्वयं निरवयवं चेदपि रूपाश्रयः यः जपाकुसुमं वा घटो वा तेषु सावयवत्वमस्ति। तत्र विद्यमानं सावयवत्वं परम्परासम्बन्धेन रूपे आनीय स्वस्मिन्नेव तादात्म्यसम्बन्धेन स्वस्मिन् रूपवत्वम् अपि योज्यते चेत् रूपस्य कथञ्चित् वारणं स्यात्, रूपस्य प्रतिबिम्बो भवति इति कथञ्चित् स्यात्। किन्तु शब्दस्य विषये कथम् उच्यते? शब्दस्य आश्रयस्तु आकाशः, सः सोऽपि निरूपः, सः निरवयवश्च। निरूपः निरवयवश्च आकाशः। तस्मिन् विद्यमानः शब्दः, तस्य शब्दस्य प्रतिशब्दात्मकः प्रतिबिम्बः उपलभ्यते अस्माभिः। अतः उच्यते शब्दस्यापि प्रतिशब्दाख्यप्रतिबिम्बोपलम्भात् तयोः सम्प्रतिपन्न प्रतिबिम्ब वैलक्षण्य अनिरूपणात्। अस्तु, सः प्रतिबिम्ब एव न इत्यपि वक्तुं न शक्यते, अवश्यं प्रतिबिम्बः एव। अतः सम्यक् इत्युक्ते अबाधितप्रतीतिरस्ति। यः शब्दः मया उच्चरितः तत् सदृश एव शब्दः तस्मात् श्रूयते इति अत्र प्रतिशब्दस्य विषये तत् सः प्रतिशब्दः प्रतिबिम्बो वा न वा इति संशयो नास्ति। सम्प्रतिपन्न इत्युक्ते प्रमया गृह्यमाणत्वात् सम्प्रतिपन्नपदं प्रयुक्तं। सम्प्रतिपन्न प्रतिबिम्बवैलक्षण्य अनिरूपणात्। अत्र प्रतिबिम्बात् इदं विलक्षणम् इति निरूपयितुं न शक्यते। अतः अत्र का अनुपपत्तिः, का वा अनुपपत्तिः स्यात्? नीरूपस्य निरवयवस्य प्रतिबिम्बे उच्यमाने इति प्रतिप्रश्नः कृतः। अतः कः आशयः? चितः अपि प्रतिबिम्बः भवितुम् अर्हति। अन्तःकरणरूपे उपाधौ चितः अपि प्रतिबिम्बः भवितुम् अर्हति इति। अस्तु, तर्हि इन्द्रियग्राह्यस्यैव प्रतिबिम्बः इति भवतु। अस्तु, निरूपं निरवयवः निरूपः अपि प्रतिबिम्बतां नाम, किन्तु यः शब्दः प्रतिबिम्बते, प्रतिशब्दत्वेन रूपेण प्रतिबिम्बते,
सः इन्द्रियग्राह्यो वर्तते। अतः अत्र प्रतिबिम्बनार्थम् इन्द्रियग्राह्यत्वं प्रयोजकत्वेन भवतु। इन्द्रियग्राह्यत्वे सत्येव तस्य तादृशपदार्थस्यैव प्रतिबिम्बः भवितुमर्हति इति भवतु इति चेत् न व्यभिचारात्। अनिन्द्रियग्राह्यस्य साक्षिप्रत्यक्षस्य आकाशस्यापि जलादौ प्रतिबिम्बोपलम्भात्। आकाशः इन्द्रियग्राह्यो न भवति। आकाशः साक्षिप्रत्यक्षेणैव गृह्यते। तर्हि साक्षिणा साक्षिभास्यः यः आकाशः सः जलादौ प्रतिबिम्बते एव। तस्य प्रतिबिम्बः जलादिषु उपलभ्यते। अतः तत्र आकाशस्य इन्द्रियग्राह्यत्वाभावेऽपि जलादिषु प्रतिबिम्बस्य उपलम्भः वर्तते एव। अतः अयमपि नियमः अयुक्तः, अस्य प्रयोजकत्वं न सिद्ध्यति इति पुनः अस्य समाधानं उक्तम्। अत्र जलादौ आकाशस्य प्रतिबिम्बः उपलभ्यते इत्यत्र किं प्रमाणम् इति स्यात् इति प्रश्नः स्यात्। तत्र उच्यते अन्यथा, तत्तु अङ्गीकर्तव्यमेव, अन्यथा जानुमात्रेऽपि उदके यत्र अस्माकं स्पष्टप्रतीतिरस्ति अल्पं जलं वर्तते इति, अत्र गहनं जलं नास्ति अल्पमेव जलमस्ति इति, तादृशे जानुमात्रेऽपि उदके अतिगम्भीरप्रतीतिः इत्युक्ते यदा तत्र आकाशप्रतिबिम्बो भवति अत्यन्तं गहनं वर्तते इति प्रतीतिस्तु भवति। तादृशप्रतीतिः कथम् उपपादयितुं शक्यते? अतः आकाशस्य जलादिषु प्रतिबिम्बः अस्ति इत्येव अङ्गीकर्तव्यं भवति। अतः उच्यते आकाशप्रतिबिम्बस्य साक्षिभास्यत्वेऽपि अधिष्ठानग्रहणार्थं चक्षुषः अपेक्षणा। अस्तु, अत्र आकाशः यदि साक्षिभास्यः अनिन्द्रियग्राह्यः इन्द्रियेण केनापि न गृह्यते, साक्षिणा भास्यमानः, किन्तु आकाशप्रतिबिम्बः कथम् इन्द्रियेण गृह्यते? सोऽपि साक्षिणा एव गृह्यते खलु इति चेत् सत्यं, सोऽपि साक्षिणा गृह्यते, किन्तु क्वचित् उपाधौ खलु प्रतिबिम्बः भवेत्। सः उपाधिस्तु चक्षुषा गृहीतव्यो भवति। प्रकृते उदाहरणे जानुमात्रे उदके इत्युक्तं, तर्हि उदकम् उपाधिः, सः उपाधिः उदकरूपः उपाधिः आदौ चक्षुषा ग्राह्यः, तत्रैव साक्षिभास्यः आकाशः प्रतिबिम्बते, सः प्रतिबिम्बोऽपि साक्षिणा गृह्यतां नाम, किन्तु चक्षुषः प्रयोगः उपाधौ अत्र पर्यवस्यति, उपाधिग्रहणे तस्य पर्यवसानं भवति इति उक्तम्। तथा च आकाशप्रतिबिम्बस्य यथा बिम्बात्मकः आकाशः साक्षिभास्यः तद्वत् आकाशप्रतिबिम्बस्य अपि साक्षिभास्यत्वम् अस्ति चेदपि अधिष्ठानग्रहणार्थं चक्षुषः अपेक्षा वर्तते। अधिष्ठानग्रहणार्थं चक्षुषः अपेक्षणात्। आचार्यः तत्र आकाशस्य उदाहरणे यद्यपि आकाशः इन्द्रियग्राह्यः न, किन्तु जलं यत्र आकाशस्य प्रतिबिम्बः दृश्यते तत्तु इन्द्रियग्राह्यं, किन्तु अत्र प्रकृते यत्र प्रतिबिम्बः आत्मनः जायते तत्तु इन्द्रियपरः अस्ति, तत्तु इन्द्रियग्राह्यं नास्ति। इन्द्रिय अग्राह्यत्वं वर्तते बुद्धौ, तर्हि समानं दृष्टान्तत्वेन कथं स्वीक्रियते? एवं ग्राह्यत्वं विवक्षितं बुद्धेर् इत्युक्ते अहं जानामि इति ग्रहणमस्ति एव खलु, इन्द्रियेण न स्यात्, किन्तु ज्ञानस्य ग्राह्यत्वं वर्तते। ज्ञानम् अभेदेन यस्मिन् उत्पद्यते तस्य ग्राह्यत्वम् अवश्यं स्वीकर्तुं शक्यते। ज्ञानं यथा ज्ञानं तस्यैव परिणामः, तदुपादानभूतम् अन्तःकरणमपि ग्राह्यम् इत्येव वक्तव्यम्। मन एव इति तस्य अभेदेनैव दर्शनात् श्रुतौ। किन्तु कठोपनिषदि तस्य परः तस्मात् परः इति परम्परया काचित् उच्यते, बुद्धेः परः आत्मा, तथा सूक्ष्मत्वमुच्यते, एवं सूक्ष्मत्वमुच्यते, नास्ति इति न, किन्तु ग्राह्यत्वम् अस्ति, इन्द्रियग्राह्यत्वं न स्यात्, ग्राह्यत्वं तु अस्ति खलु। अस्तु अस्तु। अतः ग्राह्ये पदार्थे, अत्र प्रकृते जलं तु इन्द्रियग्राह्यमस्ति,
जलं रूपः उपाधिः इन्द्रियग्राह्यः। उपाध्यन्तरम् इदानीं मनः प्रकृते उपाधिः उपाध्यन्तरं तत्र इदानीं ग्रहणं तु भवति, इन्द्रियेण न स्यात् किन्तु ग्रहणं तु अस्ति। अहं जानामि इति साक्षिभाष्यत्वम् अस्ति खलु। आं सत्यं। यथा मम मनः अधुना अत्र नास्ति, एवम् ग्राह्यत्वम् एवम् अस्ति। एवम् एवम्। अतः ग्राह्यत्वे ग्राह्ये उपाधौ एव अस्यापि ग्रहणं भवति इति वक्तुं शक्यते। अस्तु आचार्य। एवं सम्यक्। एवम् आकाशप्रतिबिम्बस्य साक्षिभाष्यत्वे अपि अधिष्ठानग्रहणार्थं चक्षुषः अपेक्षणात्। एवम् एतेन नीलं नभः इत्यादि विभ्रमे अपि चक्षुरन्वयव्यतिरेकौ व्याख्यातौ। नीलं नभः इति ग्रहणमस्ति अत्र क्वचित् प्रतिबिम्बरूपेण नभः भाति इति न, साक्षादेव ग्रहणं नीलं नभः इति। तर्हि साक्षात् यदा बिम्बत्वेन बिम्बत्वेन इति न वक्तव्यं, किन्तु साक्षादेव यत्र आकाशस्य ग्रहणं जायमानमस्ति तत्र कुतः चक्षुः संप्रयोगः अपेक्षितः? यतः चक्षुषः संप्रयोगं विना नीलं नभः इति ग्रहणं तु न सम्भवति। केवलं चक्षु अन्यथा यदि नीलं नभः आकाशः केवलं साक्षिभास्यः इत्युच्यते तर्हि येन चक्षुषः निमीलनं कृतं तेनापि आकाशः अनुभूयेत, साक्षिभास्यः खलु। तर्हि निमीलितचक्षुषा अपि पुरुषेण आकाशः अनुभूयतां नाम इति प्रश्नः स्यात्। अतः अत्र उच्यते नीलं नभः इति यः आकाशसाक्षादनुभवः तत्रापि चक्षुरन्वयव्यतिरेकौ स्तः। उन्मीलितचक्षुषः एव चक्षुस्सम्प्रयोगे सत्येव अत्र नीलं नभः इति अनुभवः, तदभावे तदभावः। तत्कथं निरूप्यते इत्युक्ते अत्र उच्यते नीलं नभः इति अन्वय अन्यथानुपपत्य किम् अनुभवान्यथानुपपत्य अत्र नभः पदेन सालोकं नभः एव स्वीकर्तव्यम्। नीलं नभः इत्यनुभवे सालोकस्य नभसः अनुभवे चक्षुस्सम्प्रयोगः भवति इति स्वीकर्तव्यम्। एवं चक्षुस्सम्प्रयुक्ते सालोके नभसि नीलत्वम् आरोप्यते इति एवमेव तत्र ग्राह्यं भवति। अतः अधिष्ठानसामान्य अंशग्रहणे अधिष्ठानग्रहणे तत्र चक्षुषः अपेक्षा इति यदुक्तं तादृशव्याख्यानम् अत्रापि युज्यते। नीलं नभः इत्यत्र अधिष्ठानं नभः, तत् स च नभः शुद्धं नभः नोच्यते, अपि तु सालोकं नभः उच्यते। तस्य ग्रहणार्थं चक्षुस्सम्प्रयोगे जायमाने तत्र नीलत्वारोपः। चक्षुस्सम्प्रयुक्ते सालोके नभसि नीलम् आरोप्यते इत्येवं निरूपणं भवितुमर्हति इत्यतः चक्षुरन्वयव्यतिरेकः अधिष्ठानग्रहणे अपेक्षते इति पूर्वं यदुक्तं तदत्रापि योजयितुं शक्यते इति चक्षुरन्वयव्यतिरेकौ व्याख्यातौ। तत्र अग्रे उच्यते तत्र सालोकस्य आकाशस्य अधिष्ठानत्वात् इदम् उक्तमेव। तस्मात् चाक्षुषबिम्बमेव रूपसापेक्षं न अन्यत् इत्यवधेयम्। एतावता निरूपणेन चाक्षुषबिम्बमेव रूपसापेक्षं, यत्र चाक्षुषस्य पदार्थस्य प्रतिबिम्बग्रहणं भवति तत्रैव रूपसापेक्षता वर्तते। तत्रैव भवतां नियमः यद् निरूपस्य प्रतिबिम्बो न भवति इति नियमः वक्तुं शक्यते। न अन्यत्र न अन्यत् इत्यवधेयम्। इदं ग्राह्यम्। तथापि आत्मनः प्रतिबिम्बे किं प्रमाणमिति चेत् शृणु। इदानीं समयः जातो वा अग्रे नेतुं शक्यते। अनेकानि प्रमाणानि दर्श्यन्ते, तदर्थः इदानीं वक्तुं शक्यते वा श्वः वक्तव्यम्? श्वः आचार्य भवितुमर्हति। अधुना प्रश्नाः भवितुमर्हन्ति आचार्य। एवम् एवं प्रश्नाः भवन्तु, प्रमाणनिरूपणं श्वः क्रियते। प्रश्नाः न सन्ति इति भाति, अथवा कालान्तरे सन्ति चेत् प्रेष्यन्ताम्, श्वः उत्तरं दीयते।
समापयामः आचार्य। अस्तु। मङ्गलम्। शङ्कराचार्यनवावतारं विश्वेश्वरं विश्वगुरुं प्रणम्य वेदान्तशास्त्रश्रवणालसानां बोधाय कुर्वे कमपि प्रयत्नम्। अस्ति वा कोऽपि प्रश्नः? नैव आचार्य। धन्यवादः महोदय। अस्तु, धन्यवादः। धन्यवादः। धन्यवादः महोदय। कोऽपि प्रश्नः अस्ति इति भाति। आचार्य तत्र भोक्तृत्वं कर्तृत्वादिकं प्रमातुः परिणामाः इत्युक्तं कथं तत् कथम्? धन्यवादः महोदय। अस्तु, प्रमात्राश्रयः किं प्रमातरि प्रमाता तस्य आश्रयः इत्युक्तं खलु। यः जीवः सः प्रमाता, सः एव प्रमायाः आश्रयः। यदा प्रमायाः आश्रयः सः प्रमाता इत्युच्यते, यदा कर्तृत्वाश्रयः कर्ता इत्युच्यते। अतः तत्र प्रमाता कर्तृत्वस्य आश्रयः इत्यस्य प्रमातृत्वेन रूपेण इति नार्थः। जीवः तदाश्रयः इत्यर्थः। प्राभाकरमते तस्य परिणामः एव प्रमा कर्तृत्वं भोक्तृत्वम् इत्यादिकं तस्यैव परिणामः इति तेषाम् अभिगमः। अस्माभिः अपि तद् अङ्गीक्रियते, किन्तु स एव साक्षी इति तु नाङ्गीक्रियते। स एव स्वपरभासकः इति तु नाङ्गीक्रियते। अग्रे इदं स्पष्टं भविष्यति। अग्रे गत्वा प्रमातृपदेन अस्माभिः किं विवक्षितम् इति यदा अवगम्यते तदानीं प्रायः प्रश्नाः अवगताः स्युः। संसर्गाभावः इत्युक्ते किमिति प्रश्नः अस्ति। संसर्गेण नास्ति इति प्रतीतिजन्यः अभावः, प्रतीतिविषयः अभावः। नाम घटः अत्र नास्ति, घटः अत्र संयोगेन नास्ति, घटः कपाले समवायेन नास्ति। कपालः एव अस्ति, घटः नोत्पन्नः, अथवा घटः ध्वस्तः इति स्थितौ समवायेन घटः अत्र नास्ति इति प्रतीत्या विषयीक्रियमाणः अभावः संसर्गाभावः इति। नाम येन केनचित् संसर्गेण, तादात्म्यभिन्नसंसर्गेण, येन केनापि संसर्गेण नास्ति इति या प्रतीतिर्भवति, तादृशप्रतीत्या विषयीक्रियमाणः अभावः संसर्गाभावः इत्युच्यते। प्रागभावः, ध्वंसः, अत्यन्ताभावः, एते त्रयः अपि संसर्गाभावः इति पदेन गृह्यन्ते। प्रागभावः इत्युक्ते उत्पत्तेः प्राक् अत्र इदानीं घटः स्वोत्पत्तेः प्राक् कपाले समवायसम्बन्धेन नास्ति इति प्रतीतिः। ध्वंसोत्तरं समवायेन घटः कपाले नास्ति इति पुनः प्रतीतिः। अतः सः संसर्गाभावः। एवमेव अत्यन्ताभावः, अत्र घटः नास्ति, अत्र घटः संयोगेन नास्ति, अथवा अत्र कपाले घटः समवायेन नास्ति इति वा भवतु, तादृश प्रतीतयः यत्र भवन्ति, संसर्ग अनेन संसर्गेण घटो नास्ति इति, तादृशः भावः संसर्गाभावो भवति। तादात्म्यसम्बन्धेन यत्र अयं घटो न, तादात्म्येन घटः अन्यः पुस्तकमन्यत्, अनयोः तादात्म्यं नास्ति। घटः अन्यः पुस्तकमन्यत्, अनयोः तादात्म्यं नास्ति इति तादात्म्यसम्बन्धेन यत्र अभावः गृह्यते सः अन्योन्याभावः इत्युच्यते। अतः संसर्गाभावः अन्योन्याभावः इति द्वेधा विभागः अभावस्य भवितुमर्हति। स एक एव प्रश्नः अधुना दृष्टः, पूर्वं न दृष्टः। अस्तु, समापयामः।